दशमस्कन्धः अथ 32 32nd चाप्टर्। श्रीशुक उवाच इति गोप्य प्रगायन्त्यः प्रलपन्त्यश्च चित्रधा रुरुदुः सुस्वरं राजन् कृष्णदर्शन लालसाः तासामाविरभूच्छौरिः स्मयमायानमुखाम्बुजः पीताम्बरधरस्रग्वी साक्षान् मन्मथः तं विलोक्यागतं प्रेष्टं प्रीत्युत्फुल्लदृशो बलाः उत्तस्तुः युगपत्सर्वा तन्वप्राणमिवागतम् काचित् कराम्बुजं शौरेः जगृहेऽञ्जलिना मुदा काचित् ददार तद्बाहुं अंसे चन्दनरूषितं काचित् अञ्जलिना गृह्णात् तन्वे ताम्बूलचर्वितम् एका तदङ्घ्रिकमलं सन्तप्ता स्तनयोरधात् एका भ्रुकुटिमाबद्य प्रेमसंरम्भविह्वला घ्नतीवैक्षत्कटाक्षेपैः सन्दष्टदशनच्छदा अपरा निमिषदृग्भ्यां जुषाना तन्मुखाम्बुजम् आपीतमपि नातृप्यत् सन्तः तच्छरणं यथा तं काचिनेत्ररन्ध्रेण हृदि कृत्य निमील्य च पुलकाङ्ग्युपगुह्यास्ते योगीवानन्दसम्प्लुता सर्वास्था केशवालोक परमोत्सवनिर्वृताः जहुर्विरहजं तापं प्राक्यं प्राप्य यथा जनाः ताभिर्वितूतशोकाभिः भगवान् अच्युतो वृतः व्यरोचतादिकं तात पुरुषशक्तिभिर्यथा तासमादाय कालिन्द्या निर्विश्य पुलिनं विभुः विकसत्कुन्दमन्दार सुरभ्य नीलषट्पदं शरच्चन्द्रांशुसन्दोह ध्वस्तदोषातमः शिवं कृष्णाया हस्ततरलाचितकोमलवालुकं तद्धर्शनाह्लादविदूतहृद्रुजो मनोरथान्तं श्रुतयो यथा ययुः स्वैरुत्तरीये कुचकुङ्कुमाकितैः अचीक्लिपन् आसनमात्मबन्धवे तत्रोपविष्टो भगवान् स ईश्वरो योगेश्वरान्तर्हृदि कल्पितासनः चकास्तगोपी परिषद्गतोर्चितः त्रैलोक्यलक्ष्म्येकपदं वपुर्ददत् सभाजयित्वा तमनङ्गदीपनं सहासलीलैक्षणविभ्रमप्रुवा संस्पर्शनेनाककृता गृहस्थयोः स्तंतुत्य ईषत्कुपिता बबाशिरे गोप्य ऊचुः भजतोऽनु भजन्त्येक एक एतद्विपर्ययं नोभयांश्च भजन्त्येक यत्तन्नो ब्रूहि साधु भोः। श्रीभगवानुवाच मिथो भजन्ति ये सख्यः स्वार्थैकान्तोद्यमाहिते न यत्र सौहृदं धर्मः स्वार्थार्थं तद्धि नान्यथा भजन्त्यभजतो ये वै करुणापितरो यथा धर्मो निरपवादोऽत्र सौहृदं च सुमध्यमाः भजतोऽपि नैव केचित् भजन्त्यभजतः कुतः
आत्मा रामा हि आप्तकामा कृतज्ञा गुरुदृगक नाहं तु सख्यो भजतोऽपि जन्तून् भजाम्यमीशाम् अनुवृत्तिवृत्तये यथा धनो लब्धधने विनष्टे तच्चिन्तयान्यन्निभृतो न वेद एवं मदर्थूञ्जितलोकवेदस्वानां हि वो मयि अनुवृत्तये बलाः मया परोक्षं भजतातिरोहितं मा सूयितुं मार्हत तत्प्रियं प्रियाः न पारयेऽहं निरवद्य संयुजा स्वसाधुकृत्यं विबुधायुषापि वः या मा भजन् दुर्गजगेह शृङ्खलाः संवृश्य तद्वः प्रतियातु साधुना इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे पूर्वार्धे रासक्रीडायां गोपीसान्त्वनं नाम 32 श्री अरगे नमः श्री अरगे नमः श्री अरगे नमः सर्वत्र गोविन्दनाम संकीर्तनं गोविन्दा गोविन्दा रासविहारी लाल की जय।